श्री कामता कामिनीया कन्या कमनीया स्वरूपिणी कस्तूरीरसिताङ्गी कुञ्जलेश्वरा ककारवर्णसर्वाङ्गी कामिनी कामसुन्दरी कामज्ञ कन्या च कामघेनोकलामिति कन्याकामस्वरूपा कोमारे कुल च कृष्ण कृष्णदेवष्टाङ्गी कुलशाली च क्रीडाङ्गी कमलाकला करलास्य करलागी च कुलकान्ता पराजिता चामुण्डा वारी नरसिंहिका वङ्गाङ्की वङ्गकाकङ्कालीमण्डलसी शिवा मायिनलमुण्डाली भरद्वत् प्रतिभूषण रत्नचन्दनशीताङ्गी सिन्दुकार घोररूपा घोरदंष्टा घोरघोरतराशुभा महादंष्टा महामायास्तु युवद

सुकेशीमुक्तकेशी चन्द्रीरकेशी मा करणपुरा प्रेतप्राणी सुमेत्रीतासना प्रिया प्रेता प्रेतभूमि कृतालया श्मशानवासिनी पुण्या पुण्यता पुलपण्डिता पुण्यदया पुण्यदेवा पुण्यस्थूलचहा पुण्यविभूषण पुण्यनामे विदेहरा वरदावर्धकाशि वृन्दहस्ता शास्त्रा चिन्नमस्तासुदासिका दक्षिणा श्यामला श्यामा सन्तापीनन्दस्तनी दिगम्बरा घोरवासन्तानि ीतविन्द्रपरायण चतुर्भुजा दशभुजा अष्टदशभुजा तथा कात्यायने जगन्माता जगति परमेश्वरी जगद्बद्धुर्जगात्रे जगदान ती दक्षिणी योगिनी जरा रक्षीरायी वेदभूषण श्रुतिस्मृति कर्म विद्याप्रिय विद्या पुरातनी चिन्ता चिन्ता स्वहा स्वहानि द्यातङ्गा च पादी अर्पणा निश्चला नीलास सती सत्यपरायण नीति सुनि सुचिस्तुषिष्टिस्तिशमा महालक्ष्मी लक्ष्मी लक्ष्मीला सरस्वती रूपिणि स्थूला सुष्मा सुष्मतरा भगवत्य परमात्मा स्वरूपा चिदानन्दस्वरूपिणि स्वनन्दानन्दिनी स्तुत्यास्तवनीया स्वाभाविनि रङ्गिणी रङ्गिनी चित्रा विचित्रा पद्मा पद्मदया पद्मा पद्माविभूषणा शाकिनी शाकिनी शाता राकिणी भ्रांतिर भ्रान्तिर्भवाणि रुद्राणि भजानि श्री शर्वरे तमिश्वायामि स्थानास्मिता धीरा तपस्विनी चार्वाङ्गी चञ्चला गोलाच्योहाचारुचरित्री तपा तपावती लज्जा प्रिष्टा दुष्ट संधात्री विशिष्टा से शेविना भीवा भयानता भीवाना दिवी प्रभावती बागिश्वरे शिन्योनाया कुण्डलिनिषङ्ख्ये विद्धि सिद्धि शुचि स्मिता रं कुमै शिरः